जगत्यद्वितीया ममापरा पश्यैतादुष्टमय्ये भविष्यन्त्यो मद्विभूतज स्वाहा ओम ततः समस्तास्तादेव्यो ब्रह्माणि प्रमुखालयम् तस्या देव्यास्तनो जग्मरेकैवासीत् तदाम्बिका स्वाहा ओम देव्यो वाच स्वाहा ओम अहं विभूत्या बहुभिर्हरूपैर्यदा स्थिता तत्संहृतं मयैकैव तुष्टां याजौ स्थिरो भव स्वाहा ओम ऋषिरोवाच स्वाहा ओम ततः प्रवर्ते युद्धं देव्याः शुम्भस्य चोभयोः पश्यतां सर्वदेवानामसुराणां च दारुणं स्वाहा ओम सर्वर्षैः शितैः शस्त्रैः तथास्त्रैश्चैव दारुणैः तयोर्युद्धमभूद्भूयः सर्वलोकभयङ्करं स्वाहा ओम दिव्यान्यस्त्राणि शतसमुच्चयान्यथाम्बिका प्रभञ्जतानि दैत्येन्द्रस्तत्प्रतिघातकर्तृभिः स्वाहा ओम मुक्ता